ಶ್ರೀ ಗಣಪತಿ ಶಾರದಾ ಗುರುಭ್ಯೋ ನಮಃ ಶ್ರೋತೃಗಳಿಗೆ ಅವಧೂತ ಗೀತೆಯ ಎರಡನೇ ಅಧ್ಯಾಯದ ಶ್ಲೋಕ ಗಾಯನಕ್ಕೆ ಸ್ವಾಗತ ಬಾಲಸ್ಯವ ವಿಷಯ ಭೋಗರತಸ್ಯ ವಾಪಿ ಮೂರ್ಖಸ್ಯ ಸೇವಕ ಜನಸ್ಯ ಗೃಹಸ್ಥಿತಸ್ಯ ಏತತ್ न ना चिंतनीय रन कथम त्यजति कॉप्यशुचो प्रविष्ट नैवा का तो चिंतनीय ग्राह्य परम गुणवता खलु सारिंदूर रहिता भुवि रूपशून्य पारं न किं नयति नौरिह गन्तुकामा प्रयत्नेन विनयेन निश्चलेन चलाचलं ग्रस्तं स्वभावतः शान्तं चैतन्यं गगनोपमम् अयत्नाच्चालयेद्यस्तु एकमेव चराचरं सर्वगं तत्कथं भिन्नमद्वैतं वर्तते मम अहमेव परं यस्मात् सारसारतरं शिवं गमागमविनिर्मुक्तम् गम నిర్వికల్పం నిరాకులం సర్వాయవనిర్ముక్ తదహం త్రిదశార్చితం సంపూర్ణ గృహామి విభాగం త్రీద ప్రమాదన సందేహరిష్యామి వృత్తిమాన్ ് ജലെ മഹദീനി ഭൂത സമാപ്യം സദൈ മൃദ്രു തീക്ഷണു ഗുണേഷു കടുക്കു കടു ത്വ ശൈത്യം मृदुत्वञ्च यता जले प्रकृतिः पुरुषः तद्वदभिन्नं प्रतिभाति मे सर्वाख्यरहितं यद्यत्सूक्ष्मासूक्ष्मतरं परम् मनो बुद्धि अतीतम् अकलङ्कं जगत्पतिम् ईदृशं सहजं यत् अहम् तत्र कथम् भवेत् त्वमेव हि कथम् तत्र कथम् तत्र चराचरम् गगनोपमं तु यत्रोपतम् तदेव गगनोपमं चैतन्यं दोषहीनं च सर्वदनम् पूर्णमेव च। पृथिव्यां चरितं नैव मारुतेन च वाहितं वारिणापि हितं नैव मध्ये व्यवस्थितम् आकाशं तेन संव्याप्तं न तद्व्याप्तम् च केनचित् सबाह्याभ्यन्तरम् तिष्ठत्

ोष विवर्जितः विष विश्वस्य रौद्रस्य मोहमूर्च्छाप्रदस्य च एकमेव विनाशाय ह्यमोघम् सहजामृतम् भावगम्यं निराकारम् साकारं दृष्टिगोचरं भावाभावविनिर्मुक्त अन्तरालं तदुच्यते बाह्यभावं भवेद्विश्च मन्त्रः प्रकृतिरुच्यते अन्तरा भ्रान्ति ज्ञानं स्थितं बाह्ये सम्यग् ज्ञानञ्च मध्यगं मध्यान्मध्यतरं नेयं नारिकेलफलाम्बूवत् पौर्णमास्यां यथा चन्द्र एक निर्मुलह। तेन तत्सदृशं पश्ये द्विधा दृष्टिर्विपर्ययः अनेनैव प्रकारेण बुद्धिभेदो न सर्वगः दाता च धीरतामेति गीयते नाम कोटिभिः गुरुप्रज्ञाप्रसादेन मूर्खो वा यदि पण्डितः यस्तु सम्बुध्यते तत् त्वं विरत्तो भव सागरात् रागद्वेषविनिर्मुक्तः सर्वभूतहिते रतः दृढबोधश्च धीरश्च स गच्छेत्परमं पदम् घटे भिन्ने घटाकाश आकाशे लीयते यथा देहभावे तथा योगी स्वरूपे परमात्मनि तेऽयं कर्ममुक्तानां मतिर्यान्तेऽपि सा गतिः न चोक्ता योगयुक्तानां मतिर्यान्तेऽपि सा गतिः या गतिः कर्मयुक्तानां सा च वागीन्द्रियाद्वदेत् योगिनां या गतिः क्वापि ह्यकथ्या भवतोर्जिता एवं ज्ञात्वा त्वमुं मार्गं योगिनां नैव कल्पितं विकल्पवर्जनं तेषां स्वयं सिद्धिः प्रवर्तते तीर्थे न्त्यजगेः यत्र कुत्र मृतोऽपि वा न योगी पश्यते गर्भम् परे ब्रह्मणि लीयते सहजमजमचिन्त्यं यस्तु पश्चेत्स्वरूपं घटति यदि यथेष्टं लिप्यते नैव दोषैः सकृदपि तदभावात् कर्म किञ्चिन्न कुर्यात् तदपि न निबद्धः सम्यमेवा तपस्वी निरामयं निष्प्रतिमं निराकृतिं निराश्रयं निर्वपुषं निराशिषं निर्द्वन्द्वनिर्मोहमलुप्तशक्तिकं तमीशमात्मानमुपैति शाश्वतम् वेदो न दीक्षा न च मुण्डनक्रिया गुरुर्न शिष्यो न च यन्त्रसम्पदः मुद्रादिकं चापि न यत्र भासते तमीशमात्मानमुपैति शाश्वतम् न शाम्भवम् शाक्तिकमानवम् न वा पिण्डञ्च रूपम् च पदादिकं न वा आरम्भनिष्पत्तिघटादिकं च न तमीषमात्मानपुमैति शाश्वतम् यस्य स्वरूपात् स चराचरं जगदुत्पद्यते तिष्ठति लीयतेऽपि पयोविकारदिव तेन बुद्बुदा स्तमीषमात्मानपुमैति शाश्वतम् निरोधो न च दृष्टिरासनं बोधोऽप्यबोधोऽपि न यत्र भासते नाडीप्रचारोऽपि न ना यत्र किञ्चित्तमीशमात्मा न शाश्वतम् नानात्वमेकत्वमुभयत्वमन्यत अणुत्वदीर्घत्वमहत्त्वशून्यत मानत्वमेयत्वसमत्वमर्जितं तमीषमात्मानपमयति शाश्वतम् सुसंयमी वा यदि वा न संयमे सुसङ्ग्रही वा यदि वा न सङ्ग्रही निष्कर्मको वा यदि वा सकर्मकः तमीषमात्मानपमैति शाश्वतम् मनो न बुद्धिर्न शरीरमिन्द्रियम् तन्मात्रभूतानि न भूतपञ्चकम् अहङ्कृतिश्चापि न भूतपञ्चकम् तमीशमात्मा न पुमैति शाश्वतम् विधौ निषेधे परमात्मताम् गते न योगिनश्चेतसि शौचं न वा शौचमलिङ्गभावन सर्वं विधेयं यथिवा निषिध्यते <inaudible> मनोवचो यत्र न शक्तमीरितुं नूनं कथं तत्र गुरूपदेशत इमां कथामुक्तवतो गुरोस्त द्युक्तस्य तत्त्वं हि समं प्रकाशते